सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। परिवर्तनम्। अमरावतीनगरे कश्चन आश्रमः आसीत्। तत्र कश्चन महर्षिः शिष्यैः सह वसति स्म। नगरस्य नागरिकाः अहर्निशं तस्य दर्शनार्थम् उपदेशश्रवणार्थं च आगच्छन्ति स्म। अतः सर्वदा आश्रमः जनैः सम्पूरितः भवति स्म। तस्मिन् आश्रमे बहवः शिष्याः अध्ययनं कुर्वन्ति स्म। तेषु एकस्य शिष्यस्य चौराभ्यासः आसीत्। सः कदाचित् एकस्मिन् दिने चौर्यसमये एव अन्यैः शिष्यैः गृहीतः। तदनन्तरं शिष्याः सर्वे गुरोः समीपं गत्वा प्रवृत्तां घटनाम् उक्त्वा एषः आश्रमात् बहिष्करणीयः, अन्यथा एतस्य दुर्बुद्धिम् अन्यान् अपि प्रभावयेत् इति निवेदितवन्तः। किन्तु गुरुः तेषां वचनं न अनुमोदितवान्। कानिचन दिनानि अतीतानि। सः शिष्यः पुनः अपि कदाचित् चौरकार्ये प्रवृत्तः जातः। तदवसरे अपि सः गृहीतः अभयत्। तदा पुनः शिष्याः सर्वे एषः बहिष्कृतः भवेत् इति गुरुं सानुरोधम् अवदन्। तदा महर्षिः तम् आहूय हितवचनानि बोधितवान्। परन्तु आश्रमात् तेन सह न बहिष्कृतः। दिनानि अतीतानि, किन्तु तस्मिन् शिष्ये दृढतया स्थितः चौराभ्यासः न अपगतः। एतेन सर्वे शिष्याः महान्तं खेदम् अनुभूतवन्तः। शिष्याः सर्वे पुनः गुरोः समीपं गत्वा, आचार्य, एतस्मात् अस्माकम् आश्रमस्य गौरवं न क्षयति। अतः एषः आश्रमात् बहिः प्रेषणीयः एव, अन्यथा अस्माकं कृते आश्रमत्यागाय अनुमतिः दीयताम् इति निवेदितवन्तः। शिष्याणां वचनं श्रुत्वा महर्षिः गाम्भीर्येण, भवन्तः आश्रमं त्यक्त्वा गन्तुम् अर्हन्ति, किन्तु अहम् एतम् आश्रमात् बहिः न प्रेषयिष्यामि इति सुदृढस्वरेण अवदत्। एवं किमर्थं? दोषी किमर्थं रक्ष्यते भवता? दोषिणा सहवासः अस्माकम् अपमानाय इति सक्रोधम् अवदन् शिष्याः। तदा महर्षिः अवदत्, श्रूयतां शिष्योत्तमाः, भवन्तः सर्वे उत्तमचारित्र्यवन्तः, उत्तमकार्यनिष्ठाः च सन्ति। तस्मात् भवन्तः कुत्रापि गत्वा विद्याम् आर्जयितुं समर्थाः, जीवनं निर्वोढुं चापि शक्ताः भवन्ति। परन्तु एषः आश्रमात् बहिष्कृतः चेत् को वा एतम् आहूय स्वसमीपे स्थापयित्वा विद्यां बोधयेत्? तस्मात् अयं यावत् उत्तमगुणवान् न भवेत् तावत् अत्रैव तिष्ठेत्। अतः भवद्भ्यः सर्वेभ्यः आश्रमात् निर्गमनाय अनुमतिः दत्ता अस्ति मया इति। एतानि वचनानि श्रुत्वा चोरशिष्यस्य मनः परिवृत्तम्। तस्य नेत्रे अश्रुपूर्णे जाते। सः गुरोः पादौ गृहीत्वा अश्रुधारया क्षालितवान्।